ॐ नमो वेङ्कटेशाय विभो परावतारा गोविन्दराजगुरुगोपकुलावतार श्रीपुरधीश्वर जयादिमदेवदेवा नाद कल्पतरो नमस्ते लीला जनता परिरक्षणार्थम् दिव्या प्रबोदशुकयोगि समप्रभावा स्वामिन् भवत्पदसरोरुहसात्कृतम् तम् योगीश्वरं कृपया प्रदेहि श्रीभूमिनायकधयाकरदिव्यमूर्ते देवादिदेवजगदेकशरण्यविष्णो गोपाङ्गनाकुचसरोरुहभृङ्गराजा गोविन्दराजविजयी देवादिदेव दी फणिराजविहङ्गराजा राजत्किरीटमणिराज विराजिताङ्ग्रे राजादिराजयदुराजकुलादिराजा गोविन्दराजविजयी भव गोपचन्द्रा सारयोगि परमाद्भुतभक्तिबद्ध आज्माल्यभूषितमहोत्पल रम्यपादा गोपाधिनादवसुदेव कुमारकृष्णा गोविन्दराजविजयी भव गोकुले

योगि दृष्टा श्रीशङ्कछित्रकमला सहितामलाङ्गा गोपीजनप्रियचरित्रविचित्रवेशा गोविन्दराजविजयी श्रीमद्वितीयपदपङ्क च भक्तिनिष्ठा श्रीभक्तिसारमुनिश्चितमुख्यतत्वा गोपीजनार्तिहर गोपजनान्तरङ्गा गो श्रीमत्पराङ्कुशमुनीन्द्रसहस्रगाता संस्तूयमानचरणाम्बुज सर्वशेषिन् गोपालवं सतिलकाच्युतपद्मनाभा गोविन्दराजविजयी भव गोपवेशा चले महति पादपपक्षिजन्मा त्वद्भक्तितः स्पृहयता कुलशेखरेण राज्ञा पुनः पुनरुपासितपादपद्मा गोविन्दराजविजयी भवगोपसज्ञा श्रीविष्णुचित् कृतमङ्गल दिव्यसूक्ते तन्मानसाम्बुरुह कल्पितनित्यवासा गोपालबालयुवतीविट सार्वभौमा गोविन्दराजविजयी भव गोवृषेन्द्रा श्रीविष्णुचेत् कुलनन्दनकल्पवल्ली गोपालकान्तविनिवेशितमाल्यलोला गोपाङ्गनाकुचकुलाचलमत्यसुप्ता गोविन्दराजविजयी भव गोदनाढ्या मुनिना परमं तदीया शेषत्वमाश्रितवता विमलिन नित्यम् प्राबोदिकस्तुतिकृतह्यवबोदिता श्रीगोविन्दराजविजयी गोपबन्धो श्रीपाणिनामकमः गीयमाना दिव्यानुभावदयमान दृगम् चलाढ्या सर्वात्मरक्षणविचक्षणचक्रपाणे गोविन्दराजविजयी भव गोपिकेन्द्रा भक्तोत्तमया परकालमुनि विश्राणितातुलमहदनमूलमन्त्रा पूर्णानुकम्पपुरुषोत्तमपुष्कराक्षा गोविन्दराजविजयी भव गोसनाता सत्त्वोत्तरे चिरमपर्वणि सक्तचित् शान्ते सदा मधुरपूर्वकवाच्मुनेन्द्रे नाथप्रसन्न हृदयाम्बुजनन्दसोना गोविन्दराजविजयी भवकुन्ददन्ता भक्तप्रसन्नकुलनायकभाष्यकारा सङ्कल्पकल्पतरुदिव्यलामलात्मन् श्रीशेषशैलकटकाश्रितशेषयिन् गोविन्दराजविजयी भव विश्वमूर्ते सेनापति लोकभारा, सेनापतिप्रणिहिता किलोकभारा श्रीवासदिव्यनगरादिपराजराजा गोविन्दराजविजयी भववेतवेद्या श्रीमच्चटारि करुणा श्रितदेमगाना पार ज्ञातमुनिसन्नुत पुण्यकीर्ते गोब्राह्मणप्रियगुरो श्रितपरिजाता गोविन्दराजगताम् कुरु मङ्गलानि